दयाकरतमोदक सदंटी साधक कलधरवसन्तक विलासिलोकरक्षक अनैकैकनायक विनाशिते बदेतकं नता ಶುಭಾಶುನಾಶಕಂ ನಮಾಮಿತ ವಿನಾಯಕಂ नमामिता विनायकम। आज शनिवार का वेंकटेश्वर का भी है, शनि भगवान का भी, हनुमंत का भी है। आज वेंकटेश्वर स्तोत्र है, इसके लिए मैं सबको बोलती हूँ वेंकटेश्वर का ये स्तोत्र है, बुक है। फिर इस संस्कृति में इसका ये सब सुनेगा, सुन लो। मैं अच्छे से पढ़ के बोलती हूँ, सब लोग देखो, सब लोग सुनो इसको, बोल के मैं सबको बोलती हूँ। एक श्री वेंकटेश्वर स्तोत्रं श्री शनिवारक प्रार्थने वेंकटेश्वर स्तोत्रं कल्याणाद्भुतगात्राय कार्मितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। श्रीलक्ष्मीनरसिंहस्तोत्रं श्रीमद्योनिनिधिनिकेतना चक्रपाणि भोगीन्द्र भोगमणिराजिता पुण्यमूर्ते योगीशा शाश्वता शरणं भवपि पोतं लक्ष्मी नरसिंह मम देहि करावल्लम्बं। श्री आञ्जनेया स्तोत्रं मनोज्जव मारुतुल्यवेग जितेन्द्रिया बुद्धिमता वरिष्ठं वातात्मजा वनरयुतमुख्यं श्रीरामचन्द्रं शिरसा नमामि। बुद्धिर्बलयशोधैर्यं निर्भयत्वरारोगता अजाडं वक्षट्टुचं च हनुमन्ता स्मरणा देवतं हनुमन्ता स्मरणा देवतं। श्री शनेश्वराय नमः। सूर्यपुत्रो दीर्घदेहा मन्दा विशालाक्ष विशालाक्ष शिवप्रियं मन्दाचरा प्रसन्नात्मा पीडं दहतु मे शनि। श्रीरामाष्टकं स्तोत्रं भजे विशेषसुन्दरं समाप्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयं जटाकलाशोभितं समस्त जटाकलाप्यशोभितं समस्तपापनाशकं स्वभाविक्तिभीतिभञ्जनं भजेह राममद्वयं निजस्वरूपबोधकं कृपाकरं भवापहं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयं। सः प्रपञ्चकल्पितं हनामरूपा वास्तवं निराकृति निरामया भजे राममद्वयं। निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेऽहं चिदेकरूपा सन्ततं भजेऽहं भजेऽहं राममद्वयं। भवापि पोतरो स्वरूपकं यशेषदेहकल्पितं गुणाकर कृपा गुणाकरं कृपाकरं भजेह राममद्वयं। महाव्याकबोधका विराजमाना वक्ष्यते परब्रह्मव्यापकं भजे राममद्वयं। श्रीशिवप्रदं सुखप्रदं भवचिदं भ्रमापह विराजमानदेशिकं भजे राममद्वयं। रामाष्टकं पठतीयं सुखकरं सुपुण्यं व्यासेन व्यासेन भासितमिदं शनुते मनुष्यं विद्यं श्रियं विपुलसौख्यमनन्तकीर्तितं। सम्प्राप्य देह विलये लभ्यते च मोक्षं सम्प्राप्य देह विलयते विलाये लभ्यते च मोक्षम्। इति श्री व्यासविरचित रामाष्टक सम्पूर्णं नवग्रह स्तोत्रं जप कुसुमा संख्याशं काश्यपेयं महादुतीतं तमोरिं सर्वपापघ्नं प्रणोति श्रीदिवाकरम्। दधिशङ्कतुषाराभ्यं चिरोर्धनवसम्भव नमामि शशिनं चोमं शम्भोर्मुकुटं भूषणं धरणिगर्भसम्भूतं श्रीभूषणं धरणिगर्भसम्भूतं विद्युशान्ति समाप्रभं कुमारं शक्तिहस्ता त्वं मङ्गलं प्रणामं मङ्गलं प्रणामं। प्रियङ्गुकलिकाश्यामां रूपेण प्रतिमं बुद्धं सौम्य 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 गुणपेतं था बुद्ध प्रणामः। देवनाञ्च ऋषीणाञ्च गुरुकाञ्चना शनिभ्यं बुद्धिभूता त्रिलोकेशं त्वं नमामि बृहस्पति। हिमकुन्दरणलाभ्यं दैत्यनं परमागुरु सर्वशास्त्र प्रवक्तरं भार्गव प्रणामाम्यं। नीलाञ्जना समभासा रविपुत्रायमग्रजं छायामार्तण्डसम्भूतं ता नमामि शनेश्वराय।